अथ सप्तदशोऽध्यायः। सूत उवाच सूत उवाच तत्र गोमिथुनं राजा हन्यमानमनाथवत् दण्डहस्तं च वृषलम् ददृशे नृपलाञ्छनम् वृषं मृणालधवलम् मेघन्तमिव बिभ्यतम् वेपमानं पदैकेन सीदन्तं शूद्रताडितं गां च धर्मदुगां दीनां वृषं शूद्रपदाहतां विवत्सां साश्रुवदनां क्षामां व्यवसमिच्छतीं पप्रच्चरथमारूढः कार्तस्वरपरिच्छदम् मेघगम्भीरया वाचा समारोपितकार्मुकः कस्त्वं मच्छरणे लोके बलाधंस्य भलान् बली नरदेवोऽसि वेषेण नटवत्कर्मणा द्विजः यस्त्वं कृष्णे गते दूरं सह गाण्डीवधन्वनां शोच्योऽसि अशोच्यान् रहसि प्रहरन् वधमर्हसि त्वं वा मृणालधवलः पादैर्न्यूनः पदाचरन् वृषरूपेण किं कश्चित् देवो नः परिखेदयन् न जातु पौरवेन्द्राणां दोर्दण्डपरिरम्भिते भूतलेऽनुपतन्त्यस्मिन् विनाते प्राणिनां शुचः मासौरभेयानुशुचो व्येतु ते वृषलाद्भयम्
मारोदीरम्बभद्रं ते मारोदीरम्बभद्रं ते मारोदीरम्बभद्रं ते खलानां महिषास्तरी खलानां महिषास्तरी खलानां महिषास्तरी यस्य राष्ट्रे प्रजाः सर्वाः यस्य राष्ट्रे प्रजाः सर्वाः यस्य राष्ट्रे प्रजाः सर्वाः त्रस्यन्ते साध्वी असाधुभिः त्रस्यन्ते साध्वी असाधुभिः त्रस्यन्ते साध्वी असाधुभिः तस्य मत्तस्य नश्यन्ति तस्य मत्तस्य नश्यन्ति तस्य मत्तस्य नश्यन्ति कीर्तिरायुर्भगो गतिः कीर्तिरायुर्भगो गतिः कीर्तिरायुर्भगो गतिः एष राज्ञां परो धर्मो एष राज्ञां परो धर्मो एष राज्ञां परो धर्मो ह्यार्तानाम् आर्तिनिग्रहः ह्यार्तानाम् आर्तिनिग्रहः ह्यार्तानाम् आर्तिनिग्रहः अतयेनं वदिष्यामि अतयेनं वदिष्यामि अतयेनं वदिष्यामि भूतद्रुहम् असत्तमम् भूतद्रुहम् असत्तमम् भूतद्रुहम् असत्तमम् को वृश्चत् तव पादां स्त्रीन् को वृश्चत् तव पादां स्त्रीन् को वृश्चत् तव पादां स्त्रीन् सौरभेय चतुष्पद सौरभेय चतुष्पद सौरभेय चतुष्पद मा भूवन् त्वादृशा राष्ट्रे मा भूवन् त्वादृशा राष्ट्रे मा भूवन् त्वादृशा राष्ट्रे राज्ञां कृष्णानुवर्तिनाम् राज्ञां कृष्णानुवर्तिनाम् राज्ञां कृष्णानुवर्तिनाम् आख्याहि वृषभद्रं वः आख्याहि वृषभद्रं वः आख्याहि वृषभद्रं वः साधूनाम् अकृतागसाम् साधूनाम् अकृतागसाम् साधूनाम् अकृतागसाम् आत्मवैरूप्यकर्तारम् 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 पार्थानाम् कीर्तिदूषणम् पार्थानाम् कीर्तिदूषणम् पार्थानाम् कीर्तिदूषणम् जनेनागस्य गं युञ्जन् जनेनागस्य गं युञ्जन् जनेनागस्य गं युञ्जन् सर्वतोऽस्य च मद्भयम् सर्वतोऽस्य च मद्भयम् सर्वतोऽस्य च मद्भयम् साधूनाम् भद्रमेव स्यात् साधूनाम् भद्रमेव स्यात् साधूनाम् भद्रमेव स्यात् असाधुदमने कृते असाधुदमने कृते असाधुदमने कृते अनागस्विह भूतेषु अनागस्विह भूतेषु अनागस्विह भूतेषु यागस्कृन्निरङ्कुशः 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 आहर्तास्मि भुजं साक्षात् आहर्तास्मि भुजं साक्षात् आहर्तास्मि भुजं साक्षात् अमर्त्यस्यापि साङ्गदम् अमर्त्यस्यापि साङ्गदम् अमर्त्यस्यापि साङ्गदम् राज्ञो हि परमो धर्मः राज्ञो हि परमो धर्मः राज्ञो हि परमो धर्मः स्वधर्मस्थानुपालनम् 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 शासतोऽन्यान् यथा शास्त्रम् शासतोऽन्यान् यथा शास्त्रम् शासतोऽन्यान् यथा शास्त्रम् अनापद्युत्पथानिह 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 धर्म उवाच धर्म उवाच धर्म उवाच एतद्वः पाण्डवेयानाम् एतद्वः पाण्डवेयानाम् एतद्वः पाण्डवेयानाम् युक्तम् आर्ताभयम् वचः युक्तम् आर्ताभयम् वचः युक्तम् आर्ताभयम् वचः येषाम् गुणगणैः कृष्णो येषाम् गुणगणैः कृष्णो
येषाम् गुणगणैः कृष्णो दौत्यादौ भगवान् कृतः दौत्यादौ भगवान् कृतः दौत्यादौ भगवान् कृतः न वयम् क्लेशबीजानि न वयम् क्लेशबीजानि न वयम् क्लेशबीजानि यतस्युः पुरुषर्षभा यतस्युः पुरुषर्षभा यतस्युः पुरुषर्षभा पुरुषम् तम् विजानीमो पुरुषम् तम् विजानीमो पुरुषम् तम् विजानीमो वाक्यभेदविमोहिताः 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 केचिद्विकल्पवसनाम् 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 आहुरात्मानमात्मनः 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 दैवमन्ये परे कर्म दैवमन्ये परे कर्म दैवमन्ये परे कर्म स्वभावम् अपरे प्रभुम् स्वभावम् अपरे प्रभुम् स्वभावम् अपरे प्रभुम् अप्रतर्क्याद् अनिर्देश्याद् अप्रतर्क्याद् अनिर्देश्याद् अप्रतर्क्याद् अनिर्देश्याद् इति केष्वपि निश्चयः इति केष्वपि निश्चयः इति केष्वपि निश्चयः अत्रानुरूपम् राजर्षे अत्रानुरूपम् राजर्षे अत्रानुरूपम् राजर्षे विमृशस्व मनीषया विमृशस्व मनीषया विमृशस्व मनीषया सूत उवाच सूत उवाच सूत उवाच एवम् धर्मे प्रवदति एवम् धर्मे प्रवदति एवम् धर्मे प्रवदति स सम्राट् द्विजसत्तम स सम्राट् द्विजसत्तम स सम्राट् द्विजसत्तम समाहितेन मनसा समाहितेन मनसा समाहितेन मनसा विकेदः पर्यचष्टतम् विकेदः पर्यचष्टतम् विकेदः पर्यचष्टतम् राजोवाच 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 धर्मम् ब्रवीषि धर्मज्ञ धर्मम् ब्रवीषि धर्मज्ञ धर्मम् ब्रवीषि धर्मज्ञ धर्मोऽसि वृषरूपधृक् धर्मोऽसि वृषरूपधृक् धर्मोऽसि वृषरूपधृक् यदधर्मकृतस्थानम् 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 सूचकस्यापि तद्भवेत् सूचकस्यापि तद्भवेत् सूचकस्यापि तद्भवेत् अथवा देवमायायाम् अथवा देवमायायाम् अथवा देवमायायाम् नूनम् गतिरगोचरा नूनम् गतिरगोचरा नूनम् गतिरगोचरा चेतसो वचसश्चापि चेतसो वचसश्चापि चेतसो वचसश्चापि भूतानामिति निश्चयः भूतानामिति निश्चयः भूतानामिति निश्चयः तपःशौचम् दया सत्यम् तपःशौचम् दया सत्यम् तपःशौचम् दया सत्यम् इति पादाः कृते कृताः इति पादाः कृते कृताः इति पादाः कृते कृताः अधर्मांशैस्त्रयो भग्नाः अधर्मांशैस्त्रयो भग्नाः अधर्मांशैस्त्रयो भग्नाः स्मयसङ्गमदैस्तव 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 इदानीम् धर्मपादस्ते इदानीम् धर्मपादस्ते इदानीम् धर्मपादस्ते सत्यम् निर्वर्तयेद्यतः सत्यम् निर्वर्तयेद्यतः सत्यम् निर्वर्तयेद्यतः तम् जिगृक्षति अधर्मोऽयम् तम् जिगृक्षति अधर्मोऽयम् तम् जिगृक्षति अधर्मोऽयम् अनृतेनैदितः कलिः अनृतेनैदितः कलिः अनृतेनैदितः कलिः इयम् च भूर्भगवता इयम् च भूर्भगवता
इयं च भूर्भगवता न्यासितोरुभरासति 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 श्रीमद्भिस्तत्पदन्यासैः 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 सर्वतः कृतकौतुका सर्वतः कृतकौतुका सर्वतः कृतकौतुका शोचत्यश्रुकला साध्वी शोचत्यश्रुकला साध्वी शोचत्यश्रुकला साध्वी दुर्भगेवोज्जितादुना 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 अब्रह्मण्या नृपव्याजाः अब्रह्मण्या नृपव्याजाः अब्रह्मण्या नृपव्याजाः शूद्रा भोक्ष्यन्ति मामिति शूद्रा भोक्ष्यन्ति मामिति शूद्रा भोक्ष्यन्ति मामिति इति धर्मं महीं चैव इति धर्मं महीं चैव इति धर्मं महीं चैव सान्त्वयित्वा महारथः सान्त्वयित्वा महारथः सान्त्वयित्वा महारथः निशातम् आददे खड्गम् निशातम् आददे खड्गम् निशातम् आददे खड्गम् कलये अधर्महेतवे कलये अधर्महेतवे कलये अधर्महेतवे तम् जिगांसुम् अभिप्रेत्य तम् जिगांसुम् अभिप्रेत्य तम् जिगांसुम् अभिप्रेत्य विहाय नृपलाञ्छनम् विहाय नृपलाञ्छनम् विहाय नृपलाञ्छनम् तत्पादमूलम् शिरसा तत्पादमूलम् शिरसा तत्पादमूलम् शिरसा समगात् भयविह्वलः समगात् भयविह्वलः समगात् भयविह्वलः पतितम् पादयोर्वीरः पतितम् पादयोर्वीरः पतितम् पादयोर्वीरः कृपया दीनवत्सलः कृपया दीनवत्सलः कृपया दीनवत्सलः शरण्यो नावदीत् श्लोक्य शरण्यो नावदीत् श्लोक्य शरण्यो नावदीत् श्लोक्य आह चेदम् हसन्निव आह चेदम् हसन्निव आह चेदम् हसन्निव राजोवाच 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 न ते गुडाकेश यशोधराणाम् न ते गुडाकेश यशोधराणाम् न ते गुडाकेश यशोधराणाम् बद्धाञ्जलेर्वै भयमस्ति किञ्चित् बद्धाञ्जलेर्वै भयमस्ति किञ्चित् बद्धाञ्जलेर्वै भयमस्ति किञ्चित् न वर्तितव्यम् भवता कथञ्चन न वर्तितव्यम् भवता कथञ्चन न वर्तितव्यम् भवता कथञ्चन क्षेत्रे मदीये त्वम् अधर्मबन्धुः क्षेत्रे मदीये त्वम् अधर्मबन्धुः क्षेत्रे मदीये त्वम् अधर्मबन्धुः त्वाम् वर्तमानम् नरदेवदेहेषु त्वाम् वर्तमानम् नरदेवदेहेषु त्वाम् वर्तमानम् नरदेवदेहेषु अनुप्रवृत्तोऽयम् अधर्मपूगः अनुप्रवृत्तोऽयम् अधर्मपूगः अनुप्रवृत्तोऽयम् अधर्मपूगः लोभोऽनृतम् चौर्यम् अनार्यमंहो लोभोऽनृतम् चौर्यम् अनार्यमंहो लोभोऽनृतम् चौर्यम् अनार्यमंहो ज्येष्ठा च माया कलहश्च दम्भः ज्येष्ठा च माया कलहश्च दम्भः ज्येष्ठा च माया कलहश्च दम्भः न वर्तितव्यम् तदधर्मबन्धो न वर्तितव्यम् तदधर्मबन्धो न वर्तितव्यम् तदधर्मबन्धो धर्मेण सत्येन च वर्तितव्ये धर्मेण सत्येन च वर्तितव्ये धर्मेण सत्येन च वर्तितव्ये ब्रह्मावर्ते यत्र यजन्ति यज्ञैः ब्रह्मावर्ते यत्र यजन्ति यज्ञैः ब्रह्मावर्ते यत्र यजन्ति यज्ञैः
यज्ञेश्वरम् यज्ञवितानविज्ञाः यज्ञेश्वरम् यज्ञवितानविज्ञाः यज्ञेश्वरम् यज्ञवितानविज्ञाः यस्मिन् हरिः भगवान् युज्यमान यस्मिन् हरिः भगवान् युज्यमान यस्मिन् हरिः भगवान् युज्यमान युज्यामूर्तिर्यजताम् शन्तनोति युज्यामूर्तिर्यजताम् शन्तनोति युज्यामूर्तिर्यजताम् शन्तनोति कामान् अमोघान् स्थिरजङ्गमानाम् कामान् अमोघान् स्थिरजङ्गमानाम् कामान् अमोघान् स्थिरजङ्गमानाम् अन्तर्बहिर्वायुरिवैष आत्मा अन्तर्बहिर्वायुरिवैष आत्मा अन्तर्बहिर्वायुरिवैष आत्मा सूत उवाच सूत उवाच सूत उवाच परीक्षितैवमादिष्टः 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 सकलिर्जातवेपतुः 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 तमुद्यतासि माहेदम् तमुद्यतासि माहेदम् तमुद्यतासि माहेदम् दण्डपाणिमिवोद्यतम् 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 कलिरुवाच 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 यत्र क्वचन वत्स्यामि यत्र क्वचन वत्स्यामि यत्र क्वचन वत्स्यामि सार्वभौमतवाज्ञया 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 लक्षये तत्र तत्रापि लक्षये तत्र तत्रापि लक्षये तत्र तत्रापि त्वामात्तेषु शरासनम् त्वामात्तेषु शरासनम् त्वामात्तेषु शरासनम् तन्मे धर्मभृताम् श्रेष्ठा तन्मे धर्मभृताम् श्रेष्ठा तन्मे धर्मभृताम् श्रेष्ठा स्थानम् निर्देष्टुमर्हसि स्थानम् निर्देष्टुमर्हसि स्थानम् निर्देष्टुमर्हसि यत्रैव नियतो वत्स्य यत्रैव नियतो वत्स्य यत्रैव नियतो वत्स्य आतिष्ठन्स्तेऽनुशासनम् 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 सूत उवाच सूत उवाच सूत उवाच अभ्यर्थितस्तदा तस्मै अभ्यर्थितस्तदा तस्मै अभ्यर्थितस्तदा तस्मै स्थानानि कलये ददौ स्थानानि कलये ददौ स्थानानि कलये ददौ द्यूतम् पानम् स्त्रियः सूना द्यूतम् पानम् स्त्रियः सूना द्यूतम् पानम् स्त्रियः सूना यत्राधर्मश्चतुर्विधः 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 पुनश्च याचमानाय पुनश्च याचमानाय पुनश्च याचमानाय जातरूपम् अदात्प्रभुः जातरूपम् अदात्प्रभुः जातरूपम् अदात्प्रभुः ततो नृतम् मदम् कामम् ततो नृतम् मदम् कामम् ततो नृतम् मदम् कामम् रजो वैरम् च पञ्चमम् रजो वैरम् च पञ्चमम् रजो वैरम् च पञ्चमम् अमूनी पञ्चस्थानानि अमूनी पञ्चस्थानानि अमूनी पञ्चस्थानानि ह्यधर्मप्रभवः कलिः ह्यधर्मप्रभवः कलिः ह्यधर्मप्रभवः कलिः औत्तरेयेण दत्तानि औत्तरेयेण दत्तानि औत्तरेयेण दत्तानि न्यवसत् तन्निदेशकृत् न्यवसत् तन्निदेशकृत् न्यवसत् तन्निदेशकृत् अथैतानि न सेवेत अथैतानि न सेवेत अथैतानि न सेवेत बुभूषुः पुरुषः क्वचित् बुभूषुः पुरुषः क्वचित् बुभूषुः पुरुषः क्वचित् विशेषतो धर्मशीलो विशेषतो धर्मशीलो विशेषतो धर्मशीलो राजा लोकपतिर्गुरुः
राजा लोकपतिर्गुरुः राजा लोकपतिर्गुरुः वृषस्य नष्टां स्त्रीन् पादान् वृषस्य नष्टां स्त्रीन् पादान् वृषस्य नष्टां स्त्रीन् पादान् तपःशौचं दयामिति तपःशौचं दयामिति तपःशौचं दयामिति प्रतिसन्धराश्वास्य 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 महीं च समवर्धयत् महीं च समवर्धयत् महीं च समवर्धयत् स एष येतर्ह्यध्यास्त स एष येतर्ह्यध्यास्त स एष येतर्ह्यध्यास्त आसनं पार्थिवोचितम् आसनं पार्थिवोचितम् आसनं पार्थिवोचितम् पितामहेनोपन्यस्तम् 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 राज्ञारण्यम् विविक्षता राज्ञारण्यम् विविक्षता राज्ञारण्यम् विविक्षता आस्तेऽधुना स राजर्षिः आस्तेऽधुना स राजर्षिः आस्तेऽधुना स राजर्षिः कौरवेन्द्रश्रियोल्लसन् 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 गजाह्वये महाभागः गजाह्वये महाभागः गजाह्वये महाभागः चक्रवर्ती बृहत्श्रवाः चक्रवर्ती बृहत्श्रवाः चक्रवर्ती बृहत्श्रवाः इत्थं भूतानुभावोऽयम् इत्थं भूतानुभावोऽयम् इत्थं भूतानुभावोऽयम् अभिमन्युसुतो नृपः अभिमन्युसुतो नृपः अभिमन्युसुतो नृपः यस्य पालयतः क्षोणीम् यस्य पालयतः क्षोणीम् यस्य पालयतः क्षोणीम् यूयम् सत्राय दीक्षिताः यूयम् सत्राय दीक्षिताः यूयम् सत्राय दीक्षिताः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे 17 श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द सद्गुरुनाथ महाराज की जय।